बोलिए चंद्र भगवान की जय, हनुमान जी महाराज की जय। अथ हनुमान एक सौ आठ पाठ ओम श्री आंजनेय नमः ओम महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीतादेवीमुद्राप्रदायिकाय नमः ॐ अशोकवनिकाक्षेत्रे नमः ॐ शर्वमायाविभञ्जनाय नमः ॐ शार्वबन्धविमोक्त्रे नमः ॐ रक्षोबिन्दवंस्कारकाय नमः ॐ परविद्यापरिहाराय नमः ॐ परशौर्यविनाशनाय नमः ॐ परमन्त्रनिराकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ भीमसेन भीमसेनसहायकृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजाधूम्रमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ॐ कपिसेनानायकाय नमः ॐ भविष्यचतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ चञ्चलद्वाल्सन्नदलम्बमान् शिखोज्ज्वलाय नमः ॐ गन्धर्वविद्यातत्त्वग्नाय नमः ॐ महाबलपराक्रमाय नमः ॐ कारागृहविमोकत्रे नमः ॐ शृङ्खलाबन्धमोचकाय नमः ॐ सागरोतारकाय नमः ॐ प्राय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ केशरीपुत्राय नमः ॐ सिताशोकनिवारणाय नमः ॐ अञ्जनागर्भशम्भुताय नमः ॐ बलार्कसदृशाननाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ वज्रकायाय नमः ॐ महाध्युतये नमः ॐ चिरञ्जीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकारविघातकाय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ लङ्किणिभञ्जनाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ॐ गन्धमादनशैलस्थाय नमः ॐ लङ्कापूर्विदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः सुराय नमः ॐ दैत्यकुलान्तिकाय नमः ॐ सुरार्चिताय नमः ॐ महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः ॐ वाधिर्ममेनाकपूजिताय नमः ॐ कबलीकृमार्ताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महिरावणमर्दनाय नमः ॐ स्फटिकभाय नमः ॐ वाग्धीशाय नमः ॐ नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवे नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवन्नगाहत्रे नमः ॐ सूचये नमः ॐ वाग्मिने नमः ॐ दृढव्रताय नमः ॐ कालनेमिप्रमथनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ दान्ताय नमः ॐ शन्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्डमहापद्मते नमः ॐ योगिने नमः ॐ रामकथालोलाय नमः ॐ सितान्वणपण्डिताय नमः ॐ वज्रद्रष्टाय नमः ॐ वज्रनखाय नमः ॐ रुद्रवीर्यसमुद्भवाय नमः ॐ इन्द्रजित्प्रहितामुग्ब्रह्मास्त्रविनिवारकाय नमः ॐ पार्थजाग्रसंवासिने नमः ॐ शपरभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जमवत्प्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवादुरन्धराय नमः इति श्रीहनुमान् एकशो पाठः बोलि श्रीरामचन्द्र भगवान की जय हनुमान जी महाराज की जय